नमस्कार मित्रों, स्वागत है आपका हमारे चैनल पर। मित्रों, आज हम आपको भगवान शिव का मंत्र सुनाने जा रहे हैं। यह मंत्र बहुत ही चमत्कारिक मंत्र है और अगर यह मंत्र आपने सोमवार के दिन सुन लिया तो और भी अच्छा होगा, क्योंकि भगवान शिव का दिन सोमवार होता है। मित्रों, इस मंत्र को 108 बार अवश्य सुनना है या फिर आप जप कर सकते हैं। यदि आप जप करने में असमर्थ हैं तो इस मंत्र को अपने मोबाइल पर चलाकर 108 बार अवश्य सुन लें। यह मंत्र बहुत चमत्कारिक मंत्र है। इस मंत्र को सुनने के बाद आपके जीवन में कभी भी बुरा वक्त नहीं आएगा। भगवान शिव बहुत भोले हैं और आपकी छोटी सी तपस्या से भी वो बहुत जल्द प्रसन्न हो जाते हैं। तो मित्रों, आइए उस मंत्र को जानते हैं, लेकिन उस मंत्र को सुनने से पहले आपको ये वीडियो पसंद आए तो इसे दिल से एक लाइक अवश्य करें और ऐसी ही वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब कर बेल आइकन दबा दें और कमेंट में हर हर महादेव लिखना न भूलें। तो मित्रों, मंत्र कुछ इस प्रकार है। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः।
ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः
ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः।